वैकुण्ठ वर्दित भवत्प्रसादात् अम्बोजयोनिः असृजत किल जीवदेहान् स्थास्नूनि बूरुहमयानि तथा तिरश्चा जातिं मनुष्यनिवहानपि देवभेदान् मिथ्याग्रह अस्मिमति राग अस्मिमतिरागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधांसृष्ट्वा उद्दामतामसपदार्थविधानदूनः तेने स्मरणं विशुद्धै तावस्य सर्जमनसा सनकं सनन्दम् भूयः सनातनमुनिं च सनत्कुमारं ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिकाः जुगृहुर्नवाणी तावत्प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमद्यतो जनिमृडो भवदेकदेशः नामानि मे कुरु पदानि च हाविरिञ्च इत्यादौ रुरोद किल तेन स रुद्रनामा एकादशाहयतया च विभिन्नरूपम् रुद्रं विधाय दयिता वनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रणुन्नः प्राहप्रजाविरचनाय च सादरं तम् रुद्राभिसृष्टभयदाकृति रुद्रसङ्गसम्पूर्यमाण भुवनत्रय भीतचेताः मामा प्रजाः सृज तपश्चरमङ्गलाय इत्याचष्ट कमलभू भवदिरीत्यतात्मा। तस्यात् सर्गरसिकस्य मरीचिरत्रिः तत्रा गिराः क्रतुमुनिः पुलः पुलस्त्यः अङ्गादजायतभृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवान् भवदङ्ग्रिदासः धर्मादिकान् अभिसृजन् अथ कर्दमं च वाणीं विधाय विधिः अङ्गजसङ्कुलोऽभूत् त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विरराम तमो विमुञ्चन् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन्निजाननगणात् चतुरानोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवं स्तव पदाम्बुजम् आश्रितोभूत् जानन् उपायम् अत देहम् अजो विभज्य त्रिपुं स्वभावम् अभजत मनुतद्वधूभ्यां ताभ्यां च मानुषकुलानि विवर्धयन् त्वं गोविन्दमारुतपुरेश निरुन्धिरोगान् नारायण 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 नारायण